आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः। ॐ भूर्भुवस्वः श्रीयमुनादेव्यै नमः। नैवेद्यं निवेदयामि। नैवेद्यान्ते आत्मनिजलं समर्पयामि। आरार्तिक्यं हरिः ॐ वेदग्गो हविः प्रदाननं मे अस्तु दाशवीरग्गो सर्वादानग्रस्ताये आत्मा। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः। ॐ भूर्भुवस्वः श्रीयमुनादेव्यै नमः। नैवेद्यं निवेदयामि। नैवेद्यान्ते आत्मनिजलं समर्पयामि। आरार्तिक्यं हरिः ॐ वेदग्गो हविः प्रदाननं मे अस्तु दाशवीरग्गो सर्वादानग्रस्ताये आत्मा।